जय श्री कृष्ण। प्रिय दर्शकों, बहुत बहुत स्वागत है हमारे YouTube channel पर। आज की वीडियो में हम आपको बताएंगे कि जब भी आप कोई अनुष्ठान करते हैं और पूजा करते हैं तो प्रारंभ में कैसे करते हैं और प्रारंभ में कौन कौन मंत्र पढ़ा जाता है, हम इस वीडियो में आपको बताएंगे। इस वीडियो को पूरी अंत तक देखिएगा और ऐसे ही कर्म कांड की मंत्र सीखने के लिए हमारी एसपी स्पिरिचुअल यूट्यूब चैनल को सब्सक्राइब करिए और लाइक करने के साथ साथ जय श्री कृष्णा जरूर लिख के जाएगा। तो चलिए वीडियो को शुरू करते हैं। हरि ओम। सर्वेषां स्वस्तिं भवन्तु, सर्वेषां शान्तिर्भवन्तु, सर्वेषां पूर्णं भवन्तु, सर्वेषां मङ्गलं भवन्तु। सर्वमङ्गलमाङ्गल्ये वरन्ने वरदं शुभं नारायणं नमस्कृत्य सर्वकर्माणि कारयेत्। अभिप्रेतार्थ सिद्ध्यर्थं यः पूजितो सुरासुरैः सर्वविघ्नं विनाशाय गणाधिपतये नमो नमः। लाभस्तेषां जयस्तेषां कृततेषां परां जय जेषामिन्दिविरं श्यामो हृदयस्थो जनार्दनः। पृथितो यादुतलोका दैवतं विष्णुना धृता तं च धारयं मा नित्यं पवित्रं मासनं कुरु। अपसर्पन्तु ते भूता जे भूता भूमि संस्थिता जे भूता विघ्नकर्तारस्ते नाशन्तु शिवाज्ञया। राक्षसाश्च पिशाचाश्च वेतालश्च सरीसृपा अपसर्पन्तु ते सर्वं पूजाकर्माणि करोम्यहम्। यदत्र संस्थितभूतं स्थानमाश्रितं सर्वतः स्थानं त्यक्त्वा तत्सर्वं यत्र स्थं तत्र गच्छतु। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। वक्रतुण्डमहाकायं सूर्यकोटिसमप्रभं निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुदेवो महेश्वरः गुरु साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। हरि ओम। केशवाय नमः। ओम माधवाय नमः। ओम नारायणाय नमः। ओम पृथित्वया धृतलोकं देवी त्वं विष्णुना धृता त्वं च धारयं मां देवी पवित्रमासनं कुरु। ॐ गङ्गेश्च यमुनेश्चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु। ॐ अपवित्रो पवित्रो वा सर्वावस्थं गतोऽपि वा यः स्मरति पुण्डरीकाक्षं स वाभ्यन्तरः शुचिः। पापोऽहं पापकर्माहं पापात्मा पापसम्भवः। त्राहि मां पुण्डरीकाक्षं सर्वपापहरो हरिः सर्वक्लेशहरो हरिः सर्वदुःखं हरो हरिः। ॐ चिद्रूपिणीं महामाये दिव्यतेजसमन्विते तिष्ठ देवी शिखामध्ये तेजोवृद्धि करस्व मे। ॐ शरणागतदीनार्थं परित्राणं परायणी सर्वस्याति हरे देवी नारायणी नमोऽस्तु ते। बोधिपदेवस्वरूपं कर्मसाक्षी हवनीकृतात् यावत् कर्म समाप्ति सातावत् त्वं सुस्थिरोर्भवः। हरिः ओम्।